एक नोटबुक बनाना होगा तो लिखने के लिए। लेके आओ, अपना नोटबुक ले आना। भवत्याह मतलब लड़की का हो रहा है क्या? भवत्या, हाँ, लड़की को। हमको लग रहा है लड़की का। भवती। ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने। नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। धनस्यूतः धनस्यूतः मम धनस्यूतः। मम धनस्यूतः। घटी मम घटी। दूरवाणी मम दूरवाणी। चषकः मम चषकः। मम मम नाम वन्दना। मम नाम वन्दना। मम जनकः मम जनकः। पुत्रः। अन्म्यूट्। मम पुत्रः। सहोदरः। मम मम सहोदरः। मम सहोदरः। लेखनी मम मम लेखनी। लेखनी अङ्कनी। मम अङ्कनी। विद्यालयः मम विद्यालयः। विद्यालयः कार्यालयः मम कार्यालयः। कार्यालयः गृहम्। मम मम गृहम्। उपगृहम् सम्यक्। मम मम उपनेत्रम्। मम भव मम मम उपनेत्रम् उत्तरम्। भवतः उपनेत्रम्। भवतः उपनेत्रम्। भवत्याः उपनेत्रम्। भवत्याः भवतः उपनेत्रम्। उपनेत्रम् जनकः मम मम जनकः। जनकः। भवत्याः भवत्याः भवतः जनकः। जनकः। भवत्याः जनकः। भवतः जनकः हाँ। भवत्याः जनकः उत्तमम्। मम जनकः भवतः जनकः भवत्याः जनकः। मम भवतः भवत्याः। मम भवतः भवत्याः। मम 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 भवत्याः भवतः भवत्याः भवत्याः मम मम भवतः। भवतः भवत्याः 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 पुनः मम
मम भवतः भवतः भवत्याः जनकः जनकः मम जनकः मम जनकः भवतः जनकः भवत्याः जनकः उत्तमं जननी मम जननी भवतः जननी जननी भवत्याः जननी सहोदरः मम सहोदर भवतः सहोदर सहोदरी सहोदरी मम सहोदरी सहोदरी उत्तमं मम भवतः भवत्याः राघवेन्द्र महोदय लेखनी मम लेखनी भवतः लेखनी भवत्याः लेखनी उत्तमं श्रेयस महोदय अंकनी मम अंकनी भवतः अंकनी भवत्याः अंकनी अंकनी सम्यक् सोनाली भगिनी दूरवाणी मम दूरवाणी भवतः दूरवाणी भवत्याः दूरवाणी गृहम् अरविन्द महोदय गृहं मम गृहं भवतः गृहं भवत्याः गृहम् अनंत महोदय जनकः मम जनकः भवतः जनकः भवत्याः जनकः उत्तमं सम्यक् श्रीरञ्जनी भगिनी वाक्यं मम भवतः भवत्याः मम पुस्तकं भवतः पुस्तकं भवत्याः पुस्तकम् ईशा भगिनी मम कूपी भवतः कूपी भवत्याः कूपी गौरीशंकर महोदय मम उपनेत्रा भवतः उपनेत्रा भवत्याः उपनेत्रा उपनेत्रं सम्यक् उत्तमं मम भवतः भवत्याः स्पष्टं चषकः अस्ति चषकः अत्र अस्ति चषकः अत्र अस्ति अत्र कंसः अस्ति कंसः अत्र अस्ति स्थालिका अस्ति स्थालिका अत्र अस्ति घटी अस्ति घटी अत्र अस्ति अत्र सम्यक् जवनिका अस्ति जवनिका तत्र अस्ति जवनिका तत्र अस्ति घटी अत्र अस्ति जवनिका तत्र अस्ति तत्र अस्ति सम्यक् आसन्दः तत्र अस्ति कपाटिका तत्र अस्ति व्यजनं तत्र अस्ति दीपः तत्र अस्ति तत्र अत्र तत्र गंगा नदी अस्ति गंगा नदी अत्र नास्ति गंगा नदी तत्र नास्ति गंगा नदी अन्यत्र अस्ति गंगा नदी कुत्र अस्ति गंगा नदी अन्यत्र अस्ति उत्तमम् अत्र तत्र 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 अन्यत्र सम्यक् देवः अस्ति देवः अत्र अस्ति देवः तत्र अस्ति देवः अन्यत्र अस्ति देवः कुत्र अस्ति देवः सर्वत्र अस्ति सर्वत्र अत्र तत्र अन्यत्र कुत्र सर्वत्र अत्र पुनः अत्र अत्र तत्र अन्यत्र कुत्र सर्वत्र अन्म्यूट् अत्र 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 तत्र अन्यत्र कुत्र सर्वत्र अत्र सर्वत्र देवः अस्ति देवः अत्र अस्ति ईश्वरः अस्ति ईश्वरः कृष्णः अस्ति
कृष्ण अत्र अस्ति कृष्ण तत्र अन्यत्र अस्ति अन्यत्र कृष्ण सर्वत्र अस्ति सर्वत्र अस्ति कृष्ण सर्वत्र अस्ति संस्कृतम् अस्ति संस्कृतम् संस्कृतम् अत्र अस्ति संस्कृतम् अत्र अस्ति संस्कृतम् कुत्र अस्ति कुत्र कुत्र अन्यत्र अस्ति अस्ति संस्कृतं कुत्र कुत्र अस्ति अस्ति अन्यतरं सर्वत्र अस्ति उत्तमम् संस्कृतं सर्वत्र अस्ति अत्र तत्र अन्यत्र कुत्र सर्वत्र अनुषा शेट्टी वाक्यं चषकः बालकः गायकः देवः कृष्णः ईश्वरः बालकः अत्र अस्ति बालकः तत्र अस्ति बालकः अन्यत्र अस्ति बालकः कुत्र अस्ति बालकः सर्वत्र अस्ति उत्तमम् अनन्त महोदय कृष्ण अत्र अस्ति कृष्ण तत्र अस्ति कृष्ण अन्यत्र अस्ति कृष्ण कुत्र अस्ति and कृष्ण सर्वत्र अस्ति उत्तमम् अरविन्द महोदय ईश्वरः तत्र अस्ति ईश्वरः अत्र अस्ति ईश्वरः तत्र अस्ति ईश्वरः सर्वत्र अन्यत्र अस्ति ईश्वरः कुत्र अस्ति ईश्वरः सर्वत्र अस्ति उत्तमं सेल्वी भगिनी चषकः अत्र अस्ति चषकः तत्र अस्ति चषकः अन्यत्र अस्ति चषकः क्षम्यतां चषकः सर्वत्र अस्ति कुत्र अस्ति चषकः सर्वत्र अस्ति सम्यक् उत्तमं सेल्वी भगिनी मम उपनेत्रम् अत्र अस्ति भवत्याः उपनेत्रं कुत्र अस्ति मम उपनेत्रम् अत्र अस्ति मम नाम वन्दना भवत्याः नाम किम् मम नाम सेल्वी उत्तमं सोनाली भगिनी मम पुस्तकम् अत्र अस्ति भवत्याः पुस्तकं कुत्र अस्ति भवत्याः मम पुस्तकम् अत्र अस्ति उत्तमं मम नाम वन्दना भवत्याः नाम किम् मम नाम सोनाली रञ्जनी भगिनी मम पुत्रः तत्र अस्ति भवत्याः पुत्रः कुत्र अस्ति मम पुत्र अत्र अस्ति उत्तमं मम स्थालिका अत्र अस्ति भवत्याः स्थालिका कुत्र अस्ति मम तालिका तत्र अस्ति मम नाम वन्दना भवत्याः नाम किम् मम नाम श्रीरञ्जनी उत्तमम् ईशा भगिनी अनुषा भगिनी परस्परम् अत्र तत्र कुत्र अन्यत्र मम स्यूतः अत्र अस्ति भवत्याः स्यूतः कुत्र अस्ति मम स्यूतः तत्र अस्ति मम नाम ईशा भवत्याः नाम किम् मम नाम अनुषा मम उपनेत्रम् अत्र अस्ति भवत्याः उपनेत्रं कुत्र अस्ति मम उपनेत्रम् अन्यत्र अस्ति उत्तमं सम्यक् श्रेयस महोदय मम उपनेत्रम् अत्र अस्ति भवतः उपनेत्रं कुत्र अस्ति मम उपनेत्रम् अत्र अस्ति मम पुस्तकम् अत्र अस्ति भवतः पुस्तकं कुत्र अस्ति मम पुस्तकम् अत्र अस्ति मम नाम वन्दना भवतः नाम किम् मम नाम श्रेयसः उत्तमम् अरविन्द मम दूरवाणी अन्यत्र अस्ति भवतः दूरवाणी कुत्र अस्ति मम दूरवाणी अत्र अस्ति मम घटी तत्र अस्ति भवतः घटी कुत्र अस्ति
मम घटी तत्र अस्ति। मम नाम वन्दना। भवतः नाम किम्? मम नाम अरविन्द। उत्तमं। गौरीशङ्कर महोदय, जयकुमार महोदय। हरे कृष्ण माताजी। हरे कृष्ण। मम पुस्तकम् अत्र अस्ति, भवतः पुस्तकं कुत्र अस्ति? मम पुस्तकम् अत्र अस्ति। मम नाम जयकुमार। एकनिमिषं, गौरीशङ्कर महोदय प्रश्नः। मम नाम न, गौरीशङ्कर। पुस्तकम् उपनेत्रं लेखनी अङ्कनी। मम उपनेत्रम् अत्र अस्ति, भवतः उपनेत्रं कुत्र अस्ति? मम उपनेत्रम् अत्र अस्ति। मम नाम जयकुमार, भवतः नाम किम्? मम नाम गौरीशङ्कर, भवतः नाम किम्? मम नाम जयकुमार। उत्तमम्। अनंत महोदय, राघवेंद्र महोदय। मम उपनेत्रम् अत्र अस्ति। भवतः उपनेत्रं कुत्र अस्ति? मम उपनेत्रम् अत्र अस्ति। मम नाम राघवेंद्र महोदय प्रश्नः। लेखनी अङ्कनी पुस्तकम्। मम पुस्तकम् अत्र अस्ति। तुम पुस्तकं कुत्र अस्ति? पुनः मम पुस्तकम् अन्य अस्ति। राघवेंद्र महोदय पुनः। मम पुस्तकं तत्र अस्ति। भवतः पुस्तकं कुत्र अस्ति? मम पुस्तकम् अन्य अस्ति। अन्यत्र अस्ति। अन्यत्र अस्ति। अन्यत्र अस्ति। नाम? मम नाम अनंत बलदेव। भवतां नाम किम्? मम नाम राघवेंद्र सिंह। उत्तमं, सम्यक्। कमलनाथ महोदय, पूनम भगिनी। कमलनाथ महोदय प्रश्नः। मम सङ्गणकम् अत्र अस्ति, भवत्याः सङ्गणकं कुत्र अस्ति? मम सङ्गणकं नास्ति। प्रश्नः पूनम भगिनी प्रश्नः। मम जनकः अन्यत्र अस्ति, भवतः जनकः कुत्र अस्ति? मम जनकः तत्र अस्ति। मम दूरवाणी। मम पुस्तकम् अत्र अस्ति, भवत्याः पुस्तकं कुत्र अस्ति? मम पुस्तकम् अत्र अस्ति। नाम? मम नाम पूनम। भवतः नाम किम्? मम नाम कमलनाथ। उत्तमं, स्पष्टं। मम, भवतः, भवत्याः, अत्र, तत्र, अन्यत्र, कुत्र, सर्वत्र। बालकः अस्ति। बालकः पठति। पठति। बालकः पठति। बालकः लिखति। लिखति। पठति, लिखति। बालकः खादति। खादति। पठति, लिखति, खादति। बालकः पिबति। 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 बालकः गच्छति। गच्छति। बालकः गायति। बालकः गायति। बालकः धावति। बालकः
धावति बालकः पतति बालकः पतति बालकः हसति बालकः हसति पठति लिखति खादति पिबति गच्छति आगच्छति गच्छति आगच्छति गायति गायति नृत्यति धावति धावति पतति हसति बालकः पठति अन्म्यूट पठति पठति लिखति लिखति खादति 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 पबति खादति गच्छति खादति खादति पिबति गच्छति पिबति गच्छति गच्छति आगच्छति आगच्छति गच्छति गच्छति आगच्छति गच्छति हसति हसति क्रोधिति क्रोधिति हसति हसति रोदिति रोदिति रोदति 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 गायति गायति कुछ भी गायति नृत्यति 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 सम्यक् पठति लिखति खादति पिबति गायति नृत्यति गच्छति आगच्छति पतति हसति रोदिति सम्यक् पठति बालकः पठति बालिका पठति छात्रः पठति छात्रा पठति अध्यापकः पठति अध्यापिका पठति गायति गायकः गायति गायिका गायति पुत्रः गायति पुत्री गायति पठति वाक्यं बालकः पठति बालिका पठति लिखति बालकः लिखति बालिका लिखति खादति बालकः खादति बालिका खादति अन्म्यूट पिबति बालकः पिबति बालकः पिबति बालिका पिबति गायति बालकः गायति बालिका गायति नृत्यति बालकः नृत्यति गच्छति आगच्छति हसति रोदिति खादति पिबति पठति लिखति बालकः लिखति बालिका लिखति अपूर्वा भगिनी वदति बालकः वदति बालिका वदति नमति भक्तः नमति भक्ता नमति उत्तमं श्रेयस महोदय गच्छति
बालक गच्छति बालिका गच्छति बालकः गच्छति बालिका गच्छति कमलनाथ महोदय पठति बालकः पठति बालिका पठति सम्यक् ईशा भगिनी खादति बालकः खादति बालिका खादति जयकुमार महोदय पिबति जनक पिबति जनिका पिबति जनकः जननी उत्तमं जनक जनकः जननी पिबति जननी पिबति पुनः जनक जनक पिबति जननी पिबति उत्तमं गौरीशंकर महोदय वाक्यं खादति पिबति बालकः गच्छति गायति बालिका गायति उत्तमं सम्यक् रञ्जनी भगिनी वाक्यं वृद्धः पिबति वृद्धा पिबति उत्तमं सोनाली भगिनी वाक्यं बालकः गच्छति बालिका आगच्छति सम्यक् अरविन्द महोदय बालकः हसति बालिका रोदिति समानक्रियापदं चिन्ता नास्ति मौलिक बालकः गच्छति बालिका आगच्छति सम्यक् वेङ्कट महोदय आशा भगिनी जन हेलो वाक्यं बालिकः गच्छति बालिका आगच्छति गच्छति बालकः गच्छति बालिका गच्छति सम्यक् आशा भगिनी बालकः पिबति बालिका पिबति सम्यक् स्पष्टं बालकः पिबति बालिका पिबति गायकः गायति गायिका गायति नर्तकः नृत्यति नर्तकी नृत्यति पठति लिखति खादति पिबति सम्यक् मम नाम वन्दना अध्यापिका जननी संस्कृत छात्रा गायिका नर्तकी मम नाम वन्दना संस्कृत छात्रा अहं संस्कृत छात्रा मम नाम वन्दना अहं संस्कृत छात्रा गायिका अहं गायिका नर्तकी अहं नर्तकी जननी अहं जननी मम नाम वन्दना अहं जननी अहं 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 बालकः अहं बालकः पुरुषः अहं बालकः अहं पुरुषः अहं छात्रः अहं छात्र भक्तः अहं भक्तः अहं भक्तः देशभक्तः अहं देशभक्तः भारतीयः अहं भारतीयः छात्रः अहं छात्रः सहोदरः अहं सहोदरः गायकः अहं गायकः वैद्यः अहं वैद्यः पुत्रः अहं पुत्रः सम्यक् अहं अहं आशा भगिनी सोनाली भगिनी ईशा भगिनी अपूर्वा भगिनी दीपिका भगिनी तानिका भगिनी छात्रा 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 भारतीया अहं भारतीया भक्ता अहं भक्ता देशभक्ता अहं देशभक्ता चित्रकारी अहं चित्रकारी गायिका अहं गायिका अध्यापिका
अहम् अध्यापिका सम्यक् अहं नर्तकी सहोदरी अहं सहोदरी अहम् अहं बालकः अहं छात्रः अहं पुत्रः स्वपरिचयः मम नाम वन्दना अहं संस्कृतछात्रा स्वपरिचयः मम नाम अहम् अपूर्वा भगिनी मम नाम अपूर्वा अहं संस्कृतछात्रा गायिका नर्तकी कमलनाथ महोदय मम नाम कमलनाथः अहं पुत्रः श्रेयस मम नाम श्रेयस अहं संस्कृतछात्रा छात्रः सम्यक् दानिका भगिनी मम नाम तनिका अहं संस्कृतं छात्रा अहं सम्यक् दीपिका भगिनी अहं दीपिका मम नाम दीपिका अहं दीपिका इति सम्यक् मम नाम दीपिका अहं संस्कृतछात्रा अहं संस्कृतछात्रा गायिका नर्तकी गृहिणी महिला सहोदरी वैद्या रञ्जनी भगिनी मम नाम श्रीरञ्जनी अहं चित्रकारिका चित्रकारी सम्यक् मौलिक मम नाम मौलिक तिवारी अहं चित्रकारी आणि पुत्र चित्रकारः पुत्रः सम्यक् उत्तमम् अनङ्गा मञ्जरी मम नाम अनंग मंजरी अहं नर्तकी ओ सम्यक् उत्तमं सोनाली भगिनी मम नाम सोनाली अहं सहोदरी सम्यक् उत्तमं स्वपरिचयः मम नाम अहं सेल्वी भगिनी मम नाम सेल्वी अहं टीचर शिक्षिका अध्यापिका अध्यापिका अहम् अध्यापिका उत्तमम् अध्यापकः अध्यापिका शिक्षकः शिक्षिका सम्यक् अहं श्रेयस महोदय अहं सहोदरी भवान् सहोदरः अहं सहोदरी भवान् सहोदरी श्रेयस महोदय अहं सहोदरी भवान् सहोदरः भवान् सहोदरः कमलनाथ महोदय अहं गायिका भवान् गायकः अरविन्द महोदय अहं संस्कृतछात्रा भवान् संस्कृतछात्रः अहं छात्रा भवान् छात्रः अहं सहोदरी भवान् सहोदरः अहं महिला भवान् पुरुषः अहं गायिका भवान् गायकः भवान् अरविन्द महोदय भवान् अनंत महोदय भवान् श्रेयस महोदय भवान् अनुषा भगिनी अहं सहोदरी भवती सहोदरी अहं सहोदरी भवती सहोदरी सेल्वी भगिनी अहं छात्रा भवती शिक्षिका अहं छात्रा भवती शिक्षिका तानिका भगिनी अहं गायिका भवती नर्तकी भवती अहं भवान् भवती आशा भगिनी भवती सहोदरी रंजनी भगिनी भवती जननी सोनाली भगिनी भवती महिला अपूर्वा भगिनी भवती गायिका दीपिका भगिनी भवती सहोदरी भवान् भवती भवान् भवती भवान् भवती
अनम्यूट। भवान भवती भवान् भवति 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 जनकः जनकः जनकी जनकः जनकः जननी भवान जनकः भवान भवान जनकः भवति जननी जनकः भवति जननी भवान् जनकः भवति जननी पुत्रः पुत्री भवान् भवति पुत्री भवति भवान् पुत्र भवति पुत्री भवान पुत्रः भवती पुत्री भवान जनकः भवती जननी गायकः गायिका भवान गायकः भवती गायिका सहोदरः सहोदरी भवान भवान् सहोदरः सहोदरः भवति सहोदरी भवान् सहोदरः भवति सहोदरी भवान् सहोदरः भवति सहोदरी गायकः गायिका भवान् भवती गायिका भवान् गायिका भवति गायिका नर्तकः नर्तकी भवान् नर्तकी उत्तमं भवान् नर्तकः भवती नर्तकी भवान् गायकः भवती गायिका भवान् सहोदरः भवती सहोदरी भवान् पुत्रः भवती पुत्री दीपिका भगिनी छात्रः छात्रा छात्रः भवान् छात्रः भवती छात्रा भवान् छात्रः भवती छात्रा पुत्रः पुत्री पुत्रः भवान् पुत्रः भवती पुत्री उत्तमं नर्तकः नर्तकी भवान् चित्रकारः भवती चित्रकारी उत्तमम् आशा भगिनी भवान् भवती भवान् छात्रः भवती छात्रः छात्रा छात्रः छात्रा सम्यक् वेङ्कट महोदय भवान् जनकः भवती जननी गौरीशङ्कर महोदय भवान् नर्तका भवती नर्तकी भवान् नर्तकः भवती नर्तकी सम्यक् अहं भवान् भवती अहं भवान् भवती पठति बालकः पठति बालिका पठति लिखति बालकः लिखति बालिका लिखति खादति बालकः खादति बालिका खादति पिबति बालकः पिबति बालिका पिबति पठति बालकः पठति बालिका पठति अहं पठामि अहं पठामि बालकः पठति बालिका पठति अहं पठामि अहं पठामि बालकः लिखति बालिका लिखति अहं लिखामि अहं लिखामि बालकः लिखति अहं लिखामि पठति पठामि लिखति लिखामि बालकः खादति बालकः खादति अहं खादामि अहं खादामि बालकः खादति अहं खादामि बालकः पिबति बालकः पिबति अहं पिबामि अहं पिबामि बालकः नमति बालकः नमति अहं नमामि अहं नमामि बालकः गच्छति अहं गच्छामि गच्छामि गच्छति गच्छामि गच्छति
गच्छामि पठति पठति पठामि पठामि अहं पठति पठामि पठति पठामि पठामि लिखति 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 लिखामि गच्छति गच्छामि गच्छामि आगच्छति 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 आगच्छामि आगच्छामि नमति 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 आनमति नमति नमामि नमति नमामि नमामि पठति पठामि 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 लिखति लिखति लिखामि खादति खादति खादामि खादति खादामि मतलब खादामि खादामि पिबति पिबति नमति नमति नमामि गच्छति गच्छामि आगच्छति आगच्छामि उत्तमम् आगच्छति आगच्छामि तानिका भगिनी पठति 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 पठामि कमलनाथ महोदय खादति खादामि लिखति लिखामि गच्छति गच्छति गच्छामि गच्छति गच्छामि लिखति लिखामि पठति पठामि सम्यक् वाक्यं पठति बालकः पठति बालिका पठति अहं पठामि लिखति बालकः लिखति बालिका लिखति अहं लिखामि हसति बालकः हसति बालिका हसति अहं हसामि वाक्य अन्म्यूट पठति बालकः पठति लिखति खादति पिबति पिबति उत्तमं गच्छति आगच्छति आगच्छामि सम्यक् नमति नमामि गायति गायामि नृत्यति अहं नृत्यामि सम्यक् उत्तमं बालकः पठति बालिका पठति अहं पठामि ईशा भगिनी लिखति बालकः लिखति बालिका लिखति अहं लिखामि अनंत महोदय खादति बालकः खादति बालिका खादति अहं खादामि पिबति बालकः पिबति बालिका पिबति अहं पिबामि गच्छति बालकः गच्छति बालिका गच्छति अहं गच्छामि आगच्छति बालकः आगच्छति बालिका आगच्छति अहम् आगच्छामि आगच्छामि सम्यक् उत्तमं वैशाली भगिनी नमति बालकः नमति बालिका नमति अहं नमामि नमामि
सॉरी अहम नमामि। सम्यक्। पठति। वैशाली भगिनी पठति। बालकः पठति, बालिका पठति, अहं पठामि। उत्तमं। सेल्वी भगिनी वाक्यं। पठति, लिखति, खादति, पिबति, गच्छति, आगच्छति, हसति, रोदिति, नृत्यति, गायति, नमति। बालकः गायति, बालिका गायति, अहं गायामि। उत्तमं। पूनम भगिनी वाक्यं। बालकः नमति, बालिका नमति, अहं नमामि। अपूर्वा भगिनी। बालकः क्रीडति, बालिका क्रीडति, अहं क्रीडामि। सम्यक्। अनंग मंजरी। बालिका बालिका प्रक्षालयति, बालकः प्रक्षालयति, अहं प्रक्षालयामि। उत्तमं। सम्यक्। बालकः पठति, बालिका पठति, अहं पठामि। बालकः खादति, बालिका खादति, अहं खादामि। बालकः लिखति, बालिका लिखति, अहं लिखामि। जयकुमार। बालक लिखति, बालिका लिखति, अहं लिखामि। वदति, वदति। पुत्र हसति, पुत्री हसति, अहं हसामि। उत्तमं। सम्यक्। बालकः, बालिका, अहम्। अहं खादामि। कमलनाथ महोदय, भवान् खादतु। अहं खादामि, भवान् खादतु। अहम् आगच्छामि। जयकुमार महोदय, भवान् आगच्छतु। भवान् आगच्छतु। भवान् खादतु। राघवेंद्र महोदय, अहं गायामि, भवान् गायतु। अहं गायामि, भवान् गायतु। मौलिकः अस्ति, जनकः अस्ति। जनकः आगच्छति, वदति, मौलिका भवान् पठतु। जननी वदति, पठतु, पठतु, पठतु। पठति, पठतु। लिखति, लिखति, लिखतु। गच्छति, गच्छति, गच्छतु, गच्छतु। आगच्छति, आगच्छति, आगच्छतु, आगच्छति, आगच्छतु। आगच्छतु। खादति, खादति, खादतु, नमति, नमति, नमतु। गायति, गायति, गायतु। गायतु, नृत्यति, नृत्यतु। धावति, धावतु। हसति, हसतु। पठति, पठतु। लिखति, लिखतु। खादति, खादतु। पिबति, पिबतु। अरविंद महोदय, गच्छति, गच्छतु। सोनाली भगिनी, आगच्छति, आगच्छतु, आगच्छति, आगच्छतु। सम्यक्। गौरीशंकर महोदय, नमति, नमति, नमतु। गायति, गायति, गायतु। खादति, खादति, खादतु। सम्यक्। उत्तमम्। खादतु, भवान् खादतु, भवती खादतु। कमलनाथ महोदय, भवान् खादतु। दीपिका भगिनी, भवती खादतु। पठतु, भवान् पठतु, भवती पठतु। लिखतु, भवान् लिखतु, भवती लिखतु। गच्छतु, भवान् गच्छतु, भवती
गच्छतु आगच्छतु अनम्यूट आगच्छतु भवान् आगच्छतु भवान् आगच्छतु भवती आगच्छतु आगच्छतु नमतु भवान् नमतु भवती नमतु हसतु भवान् हसतु भवती भवती हसतु हसतु पठतु भवान् पठतु पठतु लिखतु भवान् लिखतु भवती लिखतु भवती लिखतु धावतु भवान् धावतु भवती धावतु भवतु भवान् धावतु भवान् भवती भवती धावतु धावतु सम्यक् उत्तमं दीपिका भगिनी गच्छतु अन्म्यूट भवान् गच्छतु भवती गच्छतु लिखतु शैलेश महोदय लिखतु भवान् लिखतु भवती लिखतु पठतु भवान् पठतु भवती पठतु वदतु श्रेयस महोदय वदतु भवान् वदतु भवान् वदतु भवान् वदतु भवती वदतु भवान् भवती भवान् भवति सम्यक् मौलिक पठतु भवान् पठतु भवती पठतु लिखतु भवान् लिखतु भवती लिखतु गायतु गौरीशंकर महोदय गायतु भवान् गायतु भवती गायतु वेंकट महोदय नृत्यतु वेंकट महोदय भवान् नृत्यतु भवती नृत्यतु सम्यक् पूनम भगिनी वाक्यम् भवान् पठतु भवती पठतु उत्तमम् मुरारी महोदय वाक्यम् भवान् लिखतु भवती लिखतु उत्तमम् ऋषभवाणी दास कृपया वदतु वाक्यम् वैशाली भगिनी भवान् वदतु भवती वदतु भवान् वदतु भवती वदतु भवान् पठतु भवती पठतु सम्यक् पठति बालकः पठति बालिका पठति अहं पठामि भवान् पठतु भवती पठतु पठति पठामि पठतु लिखति लिखति लिखामि लिखतु खादति खादति खादामि खादतु पठति बालकः पठति बालिका पठति अहं पठामि भवान् पठतु भवती पठतु लिखति बालकः लिखति बालिका लिखति अहं लिखामि भवान् लिखतु भवती लिखतु अन्म्यूट वदतु खादति बालकः खादति बालकः खादति बालिका खादति अहं खादामि भवान् खादामि बालिका खादतु एक निमिषं बालकः खादति बालिका खादति बालिका खादति अहं खादामि भवान् खादतु भवती खादतु भवान् खादतु भवती खादतु पिबति बालकः पिबति बालिका पिबति पिबामि भवान् पिबतु भवती
पिबतु पिबतु गायति बालकः बालकः गायति गायति बालिका गायति गायामि आमि भवान् गायतु वान् गायतु भवती गायतु भवती गायतु भवती गायतु भवती गायतु उत्तमं नमति बालकः बालकः नमति नमति बालिका नमति नमति बालिका नमति अहं नमामि भवान् नमतु भवती भवती नमा भवती नमामि नमति बालकः नमति बालिका नमति अहं नमामि भवान् नमतु भवती नमतु सोनाली भगिनी वदति बालक वदति बालिका वदति अहं वदता बालकः वदति अहं वदामि भवान् वदतु भवती वदति वदतु बालकः वदति बालिका वदति अहं वदामि वदतु बालकः वदतु बालिका वदतु अहं वदामि वदतु बालकः वदति बालिका वदति अहं वदामि भवान् वदतु भवती वदतु सम्यक् उत्तमं रञ्जनी भगिनी गायति बालकः गायति बालिका गायति अहं गगामि भवान् गायतु भवानी गायतु उत्तमं बालकः गायति बालिका गायति अहं गायामि भवान् गायतु भवती गायतु भवान् भवती सम्यक् उत्तमम् अरविन्दो महोदय पठति बालकः पठति बालिका पठति अहं पठामि भवान् पठतु भवती पठतु उत्तमं राघवेन्द्र महोदय धावति बालकः धावति बालिका धावति अहं धावामि भवान् धावतु भवती धावतु उत्तमं भवान् धावतु भवती धावतु अनुषा भगिनी एकं क्रियापदं स्वीकरोतु वाक्यं वदतु बालकः नमति बालिका नमति अहं नमामि भवान् नमातु भवती नमातु नमतु सम्यक् उत्तमं भवान् नमतु भवती नमतु कमलनाथ महोदय एकं क्रियापदं स्वीकरोतु वदतु बालकः गायति बालिका गायति अहं गायामि भवान् गायतु भवती गायतु उत्तमम् आनन्दमञ्जरी वदतु बालकः नृत्यति बालकः नृत्यति बालिका नृत्यति अहं नृत्यामि भवान् नृत्यतु भवती नृत्यतु उत्तमं सम्यक् शैलेश बालकः पठति बालिका पठति अहं पठामि भवान् पठतु भवती पठतु सम्यक् दीपिका भगिनी बालकः गच्छति बालिका गच्छति अहं गच्छामि भवान् गच्छतु भवती गच्छतु सम्यक् बालकः गच्छति बालिका गच्छति अहं गच्छामि भवान् गच्छतु भवती गच्छति सम्यक् पठति बालकः पठति बालिका पठति छात्रः पठति छात्रा पठति छात्रः पठति छात्रा पठति अहं पठामि भवान् पठतु भवती पठतु मुरारी गोपालदास महोदय वाक्यम् बालकः
खादति बालिका खादति अहं खादामि भवान् खादतु भवती खादतु। उत्तमं। जनकः जननी छात्रः छात्रा पुत्रः पुत्री गायकः गायिका। वदतु। अपूर्वा भगिनी। भक्तः नमति भक्ता नमति अहं नमामि भवान् नमतु भवती नमतु। उत्तमम्। अनीश महोदय। जनकः आगच्छति जननी आगच्छति अहम् आगच्छामि भवान् आगच्छतु भवती आगच्छतु। जनकः आगच्छति अहं जनकः आगच्छति जननी आगच्छति अहं गच्छामि आगच्छामि। सम्यक्, उत्तमं। जनकः आगच्छति जननी आगच्छति अहम् आगच्छामि भवान् आगच्छतु भवती आगच्छतु। सम्यक्। कनिका भगिनी। यस भवान् बालकः खादति बालिकः खादति अहं खादतु नो अहं खादामि भवान् खादतु भवती खादतु। सम्यक्, उत्तमं। बालकः खादति बालिका खादति अहं खादामि भवान् खादतु भवती खादतु। स्पष्टम्? अहं भवान् भवती। बालकः पठति बालिका पठति छात्रः पठति छात्रा पठति। जनकः गच्छति जननी गच्छति गायकः गायति गायिका गायति। बालकः गच्छति अहं गच्छामि बालकः गायति अहं गायामि भवान् गायतु भवती गायतु। बालकः गायति बालिका गायति अहं गायामि भवान् गायतु भवती गायतु। स्पष्टम्? शान्तिमन्त्रः। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। वदतु। संशयः अस्ति प्रश्नः अस्ति पृच्छतु। प्रश्नः अस्ति पृच्छतु। संशयः अस्ति वदतु। नास्ति नास्ति संशयः नास्ति। सम्यक्। संशयः नास्ति। हरे कृष्ण माताजी। हरे कृष्ण।